श्रीभगवानुवाच। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। श्री भगवान् उवाच। प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मनि एव आत्मना तुष्टः स्थितप्रज्ञः तदा उच्यते। श्रीभगवानुवाच। श्रीभगवानुवाच। प्रजहाति यदा कामान्। प्रजहाति यदा कामान्। सर्वान् पार्थमनोगतान्। सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टः। आत्मन्येवात्मना तुष्टः। स्थितप्रज्ञस्तदोच्यते। स्थितप्रज्ञस्तदोच्यते। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते। आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान्। आत्मन्येवात्मना तुष्टस्थितः प्रज्ञस्तदोच्यते।